श्रीगणेशवज्रपञ्जरस्तोत्रम्। श्रीगणेशाय नमः। श्रीशिव उवाच गणेशाय नमस्तुभ्यं विघ्नराजाय ढुण्डये परेशाय च हेरम्बाय पासिने नमो नमः। मूषकवाहनायैव नमः परशुपाणये दन्ताभयधरायैव त्रिनेत्राय नमो नमः। शूर्पकर्णाय वीराय चन्द्ररेखाधराय ते सिन्दूरभूषणायैव रक्तरङ्गाय ते नमः। हेरम्बाय महाविघ्नवारणाय गजानन आदिपूज्याय सर्वेषां पूज्याय ते नमो नमः। स्वानन्दवासिने तुभ्यं स्वानन्दमयमूर्तये सर्वाकाराय सर्वेषां मात्रे पित्रे नमो नमः। अनन्तोदरभावाय ब्रह्मणां पतये नमः। ब्रह्मभूताय देवाय दैत्यदानवमर्दिने अनन्तविभवायैव भक्तपालनधर्मिणे अभक्तानां विनाशाय खेलकाय नमो नमः। योगाय योगनाथाय योगिने योगदायिने सदा शान्तिस्वरूपाय शान्तिशाताय ते नमः। किं स्तौमि त्वां गणेशान ब्रह्मणस्पतिरूपिणम् योगिनो वेदवेदान्ताः शान्तिं यत्र भजन्ति च। धन्योऽहं देवपैर्देवैर्मुनिभिर्गणनायकः दर्शनात्तेद्यपादस्य परात्परतरस्य च। सामर्थ्यं देहि विघ्नेश ज्ञानरूपं त्वयि स्थितम् आज्ञानान्धकनाशार्थं भक्तितेऽव्यभिचारिणीम्। एवमुक्त्वा ननर्तासौ महादेवः सुरर्षिभिः तं जगादगणाधीशो भक्तं भक्तजनप्रियः। श्रीगणेश उवाच वज्रपञ्जरकं मे त्वं गृह्य दैत्येन्द्रसत्तमम् जहि ज्ञानमयं शम्भो विजयी सर्वदा भव। भक्तिं मदीयपादे त्वं लभसेनन्यवृत्तिजाम् यद्यदिच्छसि तत्तत्ते सफलं तु भविष्यति। त्वया कृतमिदं स्तोत्रं मदीयं यः पठेन्नरः शृणुयात् स लभेत् सर्वं वाञ्छितं सर्वदा शिव। भुक्तिं मुक्तिं पुत्रपौत्रधनधान्यादिकं लभेत्। भक्तिं मे ब्रह्मभूतत्वं श्रवणान्नात्र संशयः। भक्तिं मे ब्रह्मभूतत्वं श्रवणान्नात्र संशयः। श्रीशिवकृतं श्रीगणेशवज्रपञ्जरस्तोत्रं सम्पूर्णम्। शत्रुसंहारक एकदन्तस्तोत्रम्। श्रीगणेशाय नमः। सनत्कुमार उवाच शृणु शम्भुआदयो देवा मदासुरविनाशने उपायं कथयिष्यामि तत्कुरुध्वं मुनीश्वराः। गणेशं पूजयध्वं वै यूयं सर्वे समावृताः स बाह्यान्तरसंस्थो वै हनिष्यति मदासुरम्। सनत्कुमारवाक्यं तच्छ्रुत्वा देवर्षि सत्तमाः ऊचुस्तं प्रणिपत्यादौ भक्तिनम्रात्मकन्धराः। देवर्षय ऊचुः केनोपायेन देवेशं गणेशं मुनिसत्तमम् पूजयामो विशेषेण तं ब्रवीमि यथा तथम्। एवं पुष्टो महायोगी देवैश्च मुनिभिः सह उवाचाराधनं तेभ्यो गणपत्यो महायशाः। एकाक्षरेण तं देवं हृदि स्थं गणनायकम् विधिना पूजयध्वं च तुष्टस्तेन भविष्यति। ध्यानं तस्य प्रवक्ष्यामि शृणुध्वं सुरसत्तमाः। यूयं तं तादृशं ध्यात्वा तोषयध्वं विधानतः। एकदन्तं चतुर्बाहुं गजवक्त्रं महोदरम्
सिद्धिबुद्धिसमायुक्तं मूसकारूढमेव च नाभिशेषं सपासं वै परशुं कमलं शुभम् अभयं सन्दधन्तं च प्रसन्नवदनाम्बुजम् भक्तेभ्यो वरदं नित्यमभक्तानां निषूदनम् एतादृशं हृदि ध्यात्वा सेवध्वमेकदन्तकम् सर्वेषां हृदि संस्थोऽयं बुद्धिप्रेरकभावतः स्वयं बुद्धिपतिः साक्षादात्मा च सर्वदेहिनाम् एकशब्दात्मिका माया देहरूपा विलासिनी दन्तः सत्तात्मकः प्रोक्तः शब्दस्तत्र न संशयः मायायाधारकोऽयं वै सत्तामात्रेण संस्थितः एकदन्तो गणेशो वै कथ्यते वेदवादिभिः सर्वसत्ताधरं पूर्णमेकदन्तं गजाननं सेवध्वं भक्तिभावेन भविष्यति सदा सुखम् एवमुक्त्वा ययौ योगी ससनत्कुमार आदरात् जय हेरम्बमन्त्रं वै समुच्चरन्मुखेन सह ततो देवगणाः सर्वे मुनयस्तपसि स्थिताः एकाक्षरविधानेन तोषयामासुरादरात् पत्रभक्षा निराहारा वायुभक्षा जलाशिनः कन्दमूलफलाहाराः केचित् बभूविरे संस्थिता ध्याननिष्ठा वै जपहोमपरायणाः नानातपः प्रभावेण तोषयन् गणनायकम् गतवर्षशतेषु वै सन्तुष्ट एकदन्तकः आययौ तान् वरान् दातुं ध्यातस्तैर्यादृशस्तथा जगाद स तपोयुक्तान् मुनीन् देवन् गजाननः वरं वृणुत तुष्टोऽहं दास्यामि ब्राह्मणामराः तस्य तद्वचनं श्रुत्वा हृष्टा देवर्षयो भवन् उन्मील्य लोचने देवमपश्यन् समीपस्थितम् दृष्ट्वा मूषकसंस्थं तं प्रणयेमुस्ते गजाननम् मुनयो देवदेवेन्द्र पुपूजुर्भक्तिसंयुताः पूजयित्वा यथा न्यायं प्रणम्य करसम्पुटाः तुष्टुभूरेकदन्तं तं भक्तिनम्रात्मकन्धराः देवर्षय ऊचुः नमस्ते गजवक्त्राय गणेशाय नमो नमः अनन्तानन्दभोक्त्रे वै ब्रह्मणे ब्रह्मरूपिणे आदिमध्यान्तहीनाय चराचरमयाय ते अनन्तोदरसंस्थाय नाभिशेषाय ते नमः कर्त्रे पात्रे च संहर्त्रे त्रिगुणानामधीश्वर सर्वसत्ताधरायैव निर्गुणाय नमो नमः सिद्धिबुद्धिपते तुभ्यं सिद्धिबुद्धिप्रदाय च ब्रह्मभूताय देवेश सगुणाय नमो नमः परशुधारिणे तुभ्यं कमलहस्तशोभिने पाशाभयधरायैव महोदराय ते नमः मूषकारूढदेवाय मूषकध्वजिने नमः आदिपूज्याय सर्वाय सर्वपूज्याय ते नमः सगुणात्मककायाय निर्गुणमस्तकाय ते तयोदभेदरूपेण चैकदन्तय ते नमः देवान्तागोचरायैव वेदान्तलभ्यकाय ते योगाधीशाय वै तुभ्यं ब्रह्माधीशाय ते नमः अपारगुणधामायानन्तमाया प्रचारिणे नानावतारभेदाय शान्तिदाय नमो नमः वयं धन्या यैर्दृष्टो गणनायकः ब्रह्मभूतमयः साक्षात् प्रत्यक्षं पुरतः स्थितः एवं स्तुत्वा प्रहर्षेण ननृतुर्भक्तिसंयुताः
शाश्रुनेत्रान् सरोमाञ्चान् दृष्ट्वा तान् ढुण्ढिरब्रवीत्। एकदन्त उवाच वरं वृणुत देवेशा मनुयश्च यथेप्सितं दास्यामि तं न सन्देहो यद्यपि दुर्लभं भवेत्। भवत्कृतं मदीयं तत् स्तोत्रं सर्वार्थदं भवेत्। पठते शृण्वते देवा नानासिद्धिप्रदं द्विजाः शत्रुनाशकरं चैव सुखानन्दप्रदायकम्। पुत्रपौत्रादिकं सर्वं लभते पाठतो नरः। गृत्समद उवाच एवं तस्य वचः श्रुत्वा हर्षयुक्ताः सुरर्षयः ऊचुस्तमेकदन्तं ते प्रणम्य भक्तिभावतः। सुरर्षय ऊचुः यदि तुष्टोऽसि सर्वेश एकदन्तमहाप्रभो। यदि देयो वरो नश्चेज्जहि दुष्टं मदासुरम्। यदि देयो वरो नश्चेज्जहि दुष्टं मदासुरम्। सनकादिकमुनिकृतम् एकदन्तस्तोत्रं सम्पूर्णम्। श्रीगणपत्यथर्वशीर्षम्। ॐ भद्रं कर्णेभिरिति शान्तिः। हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वक्ष्मि सत्यं वक्ष्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तत्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वं कालत्रयातीतः। त्वं देहत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुष्यरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्।
एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाशसम् रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतद् अथर्वशिरो योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोपपातकात् प्रमुच्यते सायमधियानो दिवसकृतं पापमनाशयति प्रातरधियानो रात्रिकृतं पापमनाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापेयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनस्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यम् ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद ॐ भद्रं कर्णेभिरिति शान्तिः शान्तिः शान्तिः। श्रीगणेशवज्रपञ्जरैस्तोत्रम् श्रीगणेशाय नमः। श्रीशिव उवाच गणेशाय नमस्तुभ्यं विघ्नराजाय ढुण्डये परेशाय च हेरम्बाय पासिने नमो नमः। मूषकवाहनायैव नमः परशुपाणये दन्ताभयधरायैव त्रिनेत्राय नमो नमः। शूर्पकर्णाय वीराय चन्द्ररेखाधराय ते सिन्दूरभूषणायैव रक्तरङ्गाय ते नमः। हेरम्बाय महाविघ्नवारणाय गजानन आदिपूज्याय सर्वेषां पूज्याय ते नमो नमः। स्वानन्दवासिने तुभ्यं स्वानन्दमयमूर्तये सर्वाकाराय सर्वेषां मात्रे पित्रे नमो नमः। अनन्तोदरभावाय ब्रह्मणां पतये नमः। ब्रह्मभूताय देवाय दैत्यदानवमर्दिने अनन्तविभवायैव भक्तपालनधर्मिणे अभक्तानां विनाशाय खेलकाय नमो नमः। योगाय योगनाथाय योगिने योगदायिने सदा शान्तिस्वरूपाय शान्तिशाताय ते नमः। किं स्तौमि त्वां गणेशान ब्रह्मणस्पतिरूपिणम्
योगिनो वेदवेदान्ताः शान्तिं यत्र भजन्ति च। धन्योऽहं देवपैर्देवैर्मुनिभिर्गणनायकः दर्शनात्तेऽद्यपादस्य परात्परतरस्य च। सामर्थ्यं देहि विघ्नेश ज्ञानरूपं त्वयि स्थितम् आज्ञानान्धकनाशार्थं भक्तितेऽव्यभिचारिणीम् एवमुक्त्वा ननर्तासौ महादेवः सुरर्षिभिः तं जगादगणाधीशो भक्तं भक्तजनप्रियः। श्रीगणेश उवाच वज्रपञ्जरकं मे त्वं गृह्य दैत्येन्द्रसत्तमम् जहि ज्ञानमयं शम्भो विजयी सर्वदा भव। भक्तिं मदीयपादे त्वं लभसे नन्यवृत्तिजाम् यद्यदिच्छसि तत्तत्ते सफलं तो भविष्यति। त्वया कृतमिदं स्तोत्रं मदीयं यः पठेन्नरः शृणुयात् स लभेत् सर्वं वाञ्छितं सर्वदा शिव। भुक्तिं मुक्तिं पुत्रपौत्रधनधान्यादिकं लभेत् भक्तिं मे ब्रह्मभूतत्वं श्रवणान्नात्र संशयः। भक्तिं मे ब्रह्मभूतत्वं श्रवणान्नात्र संशयः। श्रीशिवकृतं श्रीगणेशवज्रपञ्जरस्तोत्रं सम्पूर्णम्। शत्रुसंहारक एकदन्तस्तोत्रम्। श्रीगणेशाय नमः। सनत्कुमार उवाच शृणु शम्भुआदयो देवा मदासुरविनाशने उपायं कथयिष्यामि तत्कुरुध्वं मुनीश्वराः। गणेशं पूजयध्वं वै यूयं सर्वे समावृताः सबाह्यान्तरसंस्थो वै हनिष्यति मदासुरम्। सनत्कुमारवाक्यं तच्छ्रुत्वा देवर्षि सत्तमाः ऊचुस्तं प्रणिपत्यादौ भक्तिनम्रात्मकन्धराः। देवर्षय ऊचुः केनोपायेन देवेशं गणेशं मुनिसत्तमम् पूजयामो विशेषेण तं ब्रवीमि यथा तथम्। एवं पुष्टो महायोगी देवैश्च मुनिभिः सह उवाचाराधनं तेभ्यो गाणपत्यो महायशाः। एकाक्षरेण तं देवं हृदि स्थं गणनायकम् विधिना पूजयध्वं च तुष्टस्तेन भविष्यति। ध्यानं तस्य प्रवक्ष्यामि शृणुध्वं सुरसत्तमाः। यूयं तं तादृशं ध्यात्वा तोषयध्वं विधानतः। एकदन्तं चतुर्बाहुं गजवक्त्रं महोदरम् सिद्धिबुद्धिसमायुक्तं मूषकारूढमेव च। नाभिशेषं सपाशं वै परशुं कमलं शुभम् अभयं सन्दधन्तं च प्रसन्नवदनाम्बुजम्। भक्तेभ्यो वरदं नित्यमभक्तानां निषूदनम्। एतादृशं हृदि ध्यात्वा सेवध्वं एकदन्तकम्। सर्वेषां हृदि संस्थोऽयं बुद्धिप्रेरकभावतः। स्वयं बुद्धिपतिः साक्षादात्मा च सर्वदेहिनाम्। एकशब्दात्मिका माया देहरूपा विलासिनी। दन्तः सत्तात्मकः प्रोक्तः शब्दस्तत्र न संशयः। मायायाधारकोऽयं वै सत्तामात्रेण संस्थितः। एकदन्तो गणेशो वै कथ्यते वेदवादिभिः। सर्वसत्ताधरं पूर्णमेकदन्तं गजाननम्। सेवध्वं भक्तिभावेन भविष्यति सदा सुखम्। एवमुक्त्वा ययौ योगी सनत्कुमार आदरात्। जय हेरम्बमन्त्रं वै समुच्चरन्मुखेन सह। ततो देवगणाः सर्वे मुनयस्तपसि स्थिताः। एकाक्षरविधानेन तोषयामासुरादरात्। पत्रभक्षा निराहारा वायुभक्षा जलाशिनः। कन्दमूलफलाहाराः केचित् केचित् बभूविरे।
संस्थिता ध्याननिष्ठा वै जपहोमपरायणाः नानातपः प्रभावेण तोषयन् गणनायकम् गतवर्षशतेषु वै सन्तुष्ट एकदन्तकः आययौ तान् वरान् दातुं ध्यातस्तैर्यादृशस्तथा जगादश तपोयुक्तान् मुनीन् देवन् गजाननः वरं वृणुत तुष्टोऽहं दास्यामि ब्राह्मणामराः तस्य तद्वचनं श्रुत्वा हृष्टा देवर्षयो भवन् उन्मील्य लोचने देवमपश्यन् समीपस्थितम् दृष्ट्वा मूषकसंस्थं तं प्रणयेमुस्ते गजाननम् मुनयो देवदेवेन्द्रा पुपूजुर्भक्तिसंयुताः पूजयित्वा यथा न्यायं प्रणम्य करसम्पुटाः तुष्टुवुरेकदन्तं तं भक्तिनम्रात्मकन्धराः देवर्षय ऊचुः नमस्ते गजवक्त्राय गणेशाय नमो नमः अनन्तानन्दभोक्त्रे वै ब्रह्मणे ब्रह्मरूपिणे आदिमध्यान्तहीनाय चराचरमयाय ते अनन्तोदरसंस्थाय नाभिशेषाय ते नमः कर्त्रे पात्रे च संहर्त्रे त्रिगुणानामधीश्वर सर्वसत्ताधरायैव निर्गुणाय नमो नमः सिद्धिबुद्धिपते तुभ्यं सिद्धिबुद्धिप्रदाय च ब्रह्मभूताय देवेश सगुणाय नमो नमः परशुधारिणे तुभ्यं कमलहस्तशोभिने पाशाभयधरायैव महोदराय ते नमः मूषकारूढदेवाय मूषकध्वजिने नमः आदिपूज्याय सर्वाय सर्वपूज्याय ते नमः सगुणात्मककायाय निर्गुणमस्तकाय ते तयोदभेदरूपेण चैकदन्तय ते नमः देवान्तागोचरायैव वेदान्तलभ्यकाय ते योगाधीशाय वै तुभ्यं ब्रह्माधीशाय ते नमः अपारगुणधामायानन्तमायाप्रचारिणे नानावतारभेदाय शान्तिदाय नमो नमः वयं धन्या यैर्दृष्टो गणनायकः ब्रह्मभूतमयः साक्षात् प्रत्यक्षं पुरतः स्थितः एवं स्तुत्वा प्रहर्षेण ननृतुर्भक्तिसंयुताः शाश्रुनेत्रान् सरोमाञ्चान् दृष्ट्वा तान् ढुण्ढिरब्रवीत् एकदन्त उवाच वरं वृणुत देवेशां मनुयश्च यथेप्सितं दास्यामि तं न सन्देहो यद्यपि दुर्लभं भवेत् भवत्कृतं मदीयं तत् स्तोत्रं सर्वार्थदं भवेत् पठते शृण्वते देवा नानासिद्धिप्रदं द्विजाः शत्रुनाशकरं चैव सुखानन्दप्रदायकम् पुत्रपौत्रादिकं सर्वं लभते पाठतो नरः गृत्समद उवाच एवं तस्य वचः श्रुत्वा हर्षयुक्ताः सुरर्षयः ऊचुस्तमेकदन्तं ते प्रणम्य भक्तिभावतः सुरर्षय ऊचुः यदि तुष्टोऽसि सर्वेश एकदन्तमहाप्रभो यदि देयो वरो नश्चेज्जहि दुष्टं मदासुरम् यदि देयो वरो नश्चेज्जहि दुष्टं मदासुरम् सनकादिकमुनिकृतम् एकदन्तस्तोत्रं सम्पूर्णम् श्रीगणपत्यथर्वशीर्षम् ॐ भद्रं कर्णेभिरिति शान्तिः हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि
त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वक्ष्मि सत्यं वक्ष्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुष्यरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाशसं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतद् अथर्वशिरो योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोपपातकात् प्रमुच्यते सायमधियानो दिवसकृतं पापमनाशयति प्रातर्धियानो रात्रिकृतं पापमनाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापेयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्या मनस्नं जपति
स विद्यावान् भवति इत्यथर्वणवाक्यं। ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति। स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते। स सर्वविद्भवति स सर्वविद्भवति य एवं वेद। ॐ भद्रं कर्णेभिरिति। शान्तिः शान्तिः शान्तिः। श्रीगणेशवज्रपञ्जरस्तोत्रम्। श्रीगणेशाय नमः। श्रीशिव उवाच गणेशाय नमस्तुभ्यं विघ्नराजाय ढुण्डये परेशाय च हेरम्बाय पासिने नमो नमः। मूषकवाहनायैव नमः परशुपाणये। दन्ताभयधरायैव त्रिनेत्राय नमो नमः। शूर्पकर्णाय वीराय चन्द्ररेखाधराय ते। सिन्दूरभूषणायैव रक्तरङ्गाय ते नमः। हेरम्बाय महाविघ्नवारणाय गजानन। आदिपूज्याय सर्वेषां पूज्याय ते नमो नमः। स्वानन्दवासिने तुभ्यं स्वानन्दमयमूर्तये। सर्वाकाराय सर्वेषां मात्रे पित्रे नमो नमः। अनन्तोदरभावाय ब्रह्मणां पतये नमः। ब्रह्मभूताय देवाय दैत्यदानवमर्दिने। अनन्तविभवायैव भक्तपालनधर्मिणे। अभक्तानां विनाशाय खेलकाय नमो नमः। योगाय योगनाथाय योगिने योगदायिने। सदा शान्तिस्वरूपाय शान्तिशाताय ते नमः। किं स्तौमि त्वां गणेशान ब्रह्मणस्पतिरूपिणम्। योगिनो वेदवेदान्ताः शान्तिं यत्र भजन्ति च। धन्योऽहं देवपैर्देवैर्मुनिभिर्गणनायकः। दर्शनात्तेद्यपादस्य परात्परतरस्य च। सामर्थ्यं देहि विघ्नेश ज्ञानरूपं त्वयि स्थितम्। आज्ञानान्धकनाशार्थं भक्तितेऽव्यभिचारिणीम्। एवमुक्त्वा ननर्तासौ महादेवः सुरर्षिभिः। तं जगादगणाधीशो भक्तं भक्तजनप्रियः। श्रीगणेश उवाच वज्रपञ्जरकं मे त्वं गृह्य दैतेन्द्रसत्तमम्। जहि ज्ञानमयं शम्भो विजयी सर्वदा भव। भक्तिं मदीयपादे त्वं लभसेनन्यवृत्तिजाम्। यद्यदिच्छसि तत्तत्ते सफलं तु भविष्यति। त्वया कृतमिदं स्तोत्रं मदीयं यः पठेन्नरः। शृणुयात् स लभेत् सर्वं वाञ्छितं सर्वदा शिव। भुक्तिं मुक्तिं पुत्रपौत्रधनधान्यादिकं लभेत्। भक्तिं मे ब्रह्मभूतत्वं श्रवणान्नात्र संशयः। भक्तिं मे ब्रह्मभूतत्वं श्रवणान्नात्र संशयः। श्रीशिवकृतं श्रीगणेशवज्रपञ्जरस्तोत्रं सम्पूर्णम्। शत्रुसंहारक एकदन्तस्तोत्रम्। श्रीगणेशाय नमः। सनत्कुमार उवाच शृणु संवादयो देवा मदासुरविनाशने। उपायं कथयिष्यामि तत्कुरुध्वं मुनीश्वराः।
गणेशं पूजयध्वं वै यूयं सर्वे समावृताः सबाह्यान्तरसंस्थो वै हनिष्यति मदासुरम् सनत्कुमारवाक्यं तच्छ्रुत्वा देवर्षिसत्तमाः ऊचुस्तं प्रणिपत्यादौ भक्तिनम्रात्मकन्धराः देवर्षय ऊचुः केनोपायेन देवेशं गणेशं मुनिषत्तमम् पूजयामो विशेषेण तं ब्रवीमि यथा तथम् एवं पुष्टो महायोगी देवैश्च मुनिभिः सह उवाचाराधनं तेभ्यो गाणपत्यो महायशाः एकाक्षरेण तं देवं हृदि स्थं गणनायकम् विधिना पूजयध्वं च तुष्टस्तेन भविष्यति ध्यानं तस्य प्रवक्ष्यामि शृणुध्वं सुरसत्तमाः यूयं तं तादृशं ध्यात्वा तोषयध्वं विधानतः एकदन्तं चतुर्बाहुं गजवक्त्रं महोदरम् सिद्धिबुद्धिसमायुक्तं मूषकारूढमेव च नाभिशेषं सपाशं वै परशुं कमलं शुभम् अभयं सन्दधन्तं च प्रसन्नवदनाम्बुजम् भक्तेभ्यो वरदं नित्यमभक्तानां निषूदनम् एतादृशं हृदि ध्यात्वा सेवध्वमेकदन्तकम् सर्वेषां हृदि संस्थोऽयं बुद्धिप्रेरकभावतः स्वयं बुद्धिपतिः साक्षादात्मा च सर्वदेहिनाम् एकशब्दात्मिका माया देहरूपा विलासिनी दन्तः सत्तात्मकः प्रोक्तः शब्दस्तत्र न संशयः मायायाधारकोऽयं वै सत्तामात्रेण संस्थितः एकदन्तो गणेशो वै कथ्यते वेदवादिभिः सर्वसत्ताधरं पूर्णमेकदन्तं गजाननं सेवध्वं भक्तिभावेन भविष्यति सदा सुखम् एवमुक्त्वा ययौ योगी ससनत्कुमार आदरात् जय हेरम्बमन्त्रं वै समुच्चरन्मुखेन सह ततो देवगणाः सर्वे मुनयस्तपसि स्थिताः एकाक्षरविधानेन तोषयामासुरादरात् पत्रभक्षा निराहारा वायुभक्षा जलाशिनः कन्दमूलफलाहाराः केचित् बभूविरे संस्थिता ध्याननिष्ठा वै जपहोमपरायणाः नानातपः प्रभावेण तोषयन् गणनायकम् गतवर्षशतेषु वै सन्तुष्ट एकदन्तकः आययौ तान् वरान् दातुं ध्यातस्तैर्यादृशस्तथा जगादश तपोयुक्तान् मुनीन् देवन् गजाननः वरं वृणुत तुष्टोऽहं दास्यामि ब्राह्मणामराः तस्य तद्वचनं श्रुत्वा हृष्टा देवर्षयो भवन् उन्मील्य लोचने देवमपश्यन् समीपस्थितम् दृष्ट्वा मूषकसंस्थं तं प्रणयेमुस्ते गजाननम् मुनयो देवदेवेन्द्र पुपूजुर्भक्तिसंयुताः पूजयित्वा यथा न्यायं प्रणम्य करसम्पुटाः तुष्टुबुरेकदन्तं तं भक्तिनम्रात्मकन्धराः देवर्षय ऊचुः नमस्ते गजवक्त्राय गणेशाय नमो नमः अनन्तानन्दभोक्त्रे वै ब्रह्मणे ब्रह्मरूपिणे आदिमध्यान्तहीनाय चराचरमयाय ते अनन्तोदरसंस्थाय नाभिशेषाय ते नमः कर्त्रे पात्रे च संहर्त्रे त्रिगुणानामधीश्वर सर्वसत्ताधरायैव निर्गुणाय नमो नमः सिद्धिबुद्धिपते तुभ्यं सिद्धिबुद्धिप्रदाय च ब्रह्मभूताय देवेश सगुणाय नमो नमः परशुधारिणे तुभ्यं कमलहस्तशोभिने
पाशाभयधरायैव महोदराय ते नमः। मूषकारूढदेवाय मूषकध्वजिने नमः। आदिपूज्याय सर्वाय सर्वपूज्याय ते नमः। सगुणात्मककायाय निर्गुणमस्तकाय ते तयोदभेदरूपेण चैकदन्ताय ते नमः। देवान्तागोचरायैव वेदान्तलभ्यकाय ते योगाधीशाय वैतुभ्यं ब्रह्माधीशाय ते नमः। अपारगुणधामायानन्तमाया प्रचारिणे नानावतारभेदाय शान्तिदाय नमो नमः। वयं धन्या यैर्दृष्टो गणनायकः ब्रह्मभूतमयः साक्षात् प्रत्यक्षं पुरतः स्थितः। एवं स्तुत्वा प्रहर्षेण ननृतुर्भक्तिसंयुताः शाश्रुनेत्रान् सरोमाञ्चान् दृष्ट्वा तान् ढुण्ढिरब्रवीत्। एकदन्त उवाच वरं वृणुत देवेशा मनुयश्च यथेप्सितं दास्यामि तं न सन्देहो यद्यपि दुर्लभं भवेत्। भवत्कृतं मदीयं तत् स्तोत्रं सर्वार्थदं भवेत्। पठते शृण्वते देवा नानासिद्धिप्रदं द्विजाः शत्रुनाशकरं चैव सुखानन्दप्रदायकम्। पुत्रपौत्रादिकं सर्वं लभते पाठतो नरः। गृत्समद उवाच एवं तस्य वचः श्रुत्वा हर्षयुक्ताः सुरर्षयः ऊचुस्तमेकदन्तं ते प्रणम्य भक्तिभावतः। सुरर्षय ऊचुः यदि तुष्टोऽसि सर्वेश एकदन्तमहाप्रभो। यदि देयो वरो नश्चेज्जहि दुष्टं मदासुरम्। यदि देयो वरो नश्चेज्जहि दुष्टं मदासुरम्। सनकादिकमुनिकृतम् एकदन्तस्तोत्रं सम्पूर्णम्। श्रीगणपत्यथर्वशीर्षम्। ॐ भद्रं कर्णेभिरिति शान्तिः। हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वक्ष्मि सत्यं वक्ष्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तत्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वं कालत्रयातीतः। त्वं देहत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं।
त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरोम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुष्यरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाशसम् रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतद् अथर्वशिरो योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोपपातकात् प्रमुच्यते सायमधियानो दिवसकृतं पापमनाशयति प्रातरधियानो रात्रिकृतं पापमनाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापेयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्या मनस्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यम्। ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद। ॐ भद्रं कर्णेभिरिति शान्तिः शान्तिः शान्तिः। श्रीगणेशवज्रपञ्जरैस्तोत्रम्। श्रीगणेशाय नमः। श्रीशिव उवाच गणेशाय नमस्तुभ्यं विघ्नराजाय ढुण्डये परेशाय च हेरम्बाय पासिने नमो नमः। मूषकवाहनायैव नमः परशुपाणये दन्ताभयधरायैव त्रिनेत्राय नमो नमः।
शूर्पकर्णाय वीराय चन्द्ररेखाधराय ते सिन्दूरभूषणायैव रक्तरङ्गाय ते नमः। हेरम्बाय महाविघ्नवारणाय गजानन आदिपूज्याय सर्वेषां पूज्याय ते नमो नमः। स्वानन्दवासिने तुभ्यं स्वानन्दमयमूर्तये सर्वाकाराय सर्वेषां मात्रे पित्रे नमो नमः। अनन्तोदरभावाय ब्रह्मणां पतये नमः। ब्रह्मभूताय देवाय दैत्यदानवमर्दिने अनन्तविभवायैव भक्तपालनधर्मिणे अभक्तानां विनाशाय खेलकाय नमो नमः। योगाय योगनाथाय योगिने योगदायिने सदा शान्तिस्वरूपाय शान्तिशाताय ते नमः। किं स्तौमि त्वां गणेशान ब्रह्मणस्पतिरूपिणं योगिनो वेदवेदान्ताः शान्तिं यत्र भजन्ति च। धन्योऽहं देवपैर्देवैर्मुनिभिर्गणनायकः दर्शनात्तेद्यपादस्य परात्परतरस्य च। सामर्थ्यं देहि विघ्नेश ज्ञानरूपं त्वयि स्थितम् आज्ञानान्धकनाशार्थं भक्तितेऽव्यभिचारिणीम् एवमुक्त्वा ननर्तासौ महादेवः सुरर्षिभिः तं जगादगणाधीशो भक्तं भक्तजनप्रियः। श्रीगणेश उवाच वज्रपञ्जरकं मे त्वं गृह्य दैतेन्द्रसत्तमम् जहि ज्ञानमयं शम्भो विजयी सर्वदा भव। भक्तिं मदीयपादे त्वं लभसे नन्यवृत्तिजाम् यद्यदिच्छसि तत्तत्ते सफलं तो भविष्यति। त्वया कृतमिदं स्तोत्रं मदीयं यः पठेन्नरः शृणुयात् स लभेत् सर्वं वाञ्छितं सर्वदा शिव। भुक्तिं मुक्तिं पुत्रपौत्रधनधान्यादिकं लभेत्। भक्तिं मे ब्रह्मभूतत्वं श्रवणान्नात्र संशयः। भक्तिं मे ब्रह्मभूतत्वं श्रवणान्नात्र संशयः। श्रीशिवकृतं श्रीगणेशवज्रपञ्जरस्तोत्रं सम्पूर्णम्। शत्रुसंहारक एकदन्तस्तोत्रम्। श्रीगणेशाय नमः। सनत्कुमार उवाच शृणु संवादयो देवा मदासुरविनाशने उपायं कथयिष्यामि तत्कुरुध्वं मुनीश्वराः। गणेशं पूजयध्वं वै यूयं सर्वे समावृताः सबाह्यान्तरसंस्थो वै हनिष्यति मदासुरम्। सनत्कुमारवाक्यं तच्छ्रुत्वा देवर्षिसत्तमाः ऊचुस्तं प्रणिपत्यादौ भक्तिनम्रात्मकन्धराः। देवर्षयौचुः केनोपायेन देवेशं गणेशं मुनिसत्तमम् पूजयामो विशेषेण तं ब्रवीमि यथा तथम्। एवं पुष्टो महायोगी देवैश्च मुनिभिः सह उवाचाराधनं तेभ्यो गाणपत्यो महायशाः। एकाक्षरेण तं देवं हृदि स्थं गणनायकम् विधिना पूजयध्वं च तुष्टस्तेन भविष्यति। ध्यानं तस्य प्रवक्ष्यामि शृणुध्वं सुरसत्तमाः। यूयं तं तादृशं ध्यात्वा तोषयध्वं विधानतः। एकदन्तं चतुर्बाहुं गजवक्त्रं महोदरम् सिद्धिबुद्धिसमायुक्तं मूषकारूढमेव च। नाभिशेषं सपाशं वै परशुं कमलं शुभम् अभयं सन्दधन्तं च प्रसन्नवदनाम्बुजम्। भक्तेभ्यो वरदं नित्यमभक्तानां निषूदनम्। एतादृशं हृदि ध्यात्वा सेवध्वं एकदन्तकम्। सर्वेषां हृदि संस्थोऽयं बुद्धिप्रेरकभावतः।
स्वयं बुद्धिपतिः साक्षादात्मा च सर्वदेहिनाम् एकशब्दात्मिका माया देहरूपा विलासिनी दन्तः सत्तात्मकः प्रोक्तः शब्दस्तत्र न संशयः मायायाधारकोऽयं वै सत्तामात्रेण संस्थितः एकदन्तो गणेशो वै कथ्यते वेदवादिभिः सर्वसत्ताधरं पूर्णमेकदन्तं गजाननं सेवध्वं भक्तिभावेन भविष्यति सदा सुखम् एवमुक्त्वा ययौ योगी ससनत्कुमार आदरात् जय हेरम्बमन्त्रं वै समुच्चरन्मुखेन सह ततो देवगणाः सर्वे मुनयस्तपसि स्थिताः एकाक्षरविधानेन तोषयामासुरादरात् पत्रभक्षा निराहारा वायुभक्षा जलाशिनः कन्दमूलफलाहाराः केचित् बभूविरे संस्थिता ध्याननिष्ठा वै जपहोमपरायणाः नानातपः प्रभावेण तोषयन् गणनायकम् गतवर्षशतेषु वै सन्तुष्ट एकदन्तकः आययौ तान् वरान् दातुं ध्यातस्तैर्यादृशस्तथा जगादश तपोयुक्तान् मुनीन् देवन् गजाननः वरं वृणुत तुष्टोऽहं दास्यामि ब्राह्मणामराः तस्य तद्वचनं श्रुत्वा हृष्टा देवर्षयो भवन् उन्मील्य लोचने देवमपश्यन् समीपस्थितं दृष्ट्वा मूषकसंस्थं तं प्रणयेमुस्ते गजाननम् मुनयो देवदेवेन्द्रा पुपूजुर्भक्तिसंयुताः पूजयित्वा यथा न्यायं प्रणम्य करसम्पुटाः तुष्टुवुरेकदन्तं तं भक्तिनम्रात्मकन्धराः देवर्षय ऊचुः नमस्ते गजवक्त्राय गणेशाय नमो नमः अनन्तानन्दभोक्त्रे वै ब्रह्मणे ब्रह्मरूपिणे आदिमध्यान्तहीनाय चराचरमयाय ते अनन्तोदरसंस्थाय नाभिशेषाय ते नमः कर्त्रे पात्रे च संहर्त्रे त्रिगुणानामधीश्वर सर्वसत्ताधरायैव निर्गुणाय नमो नमः सिद्धिबुद्धिपते तुभ्यं सिद्धिबुद्धिप्रदाय च ब्रह्मभूताय देवेश सगुणाय नमो नमः परशुधारिणे तुभ्यं कमलहस्तशोभिने पाशाभयधरायैव महोदराय ते नमः मूषकारूढदेवाय मूषकध्वजिने नमः आदिपूज्याय सर्वाय सर्वपूज्याय ते नमः सगुणात्मककायाय निर्गुणमस्तकाय ते तयोदभेदरूपेण चैकदन्तय ते नमः देवान्तागोचरायैव वेदान्तलभ्यकाय ते योगाधीशाय वै तुभ्यं ब्रह्माधीशाय ते नमः अपारगुणधामायानन्तमायाप्रचारिणे नानावतारभेदाय शान्तिदाय नमो नमः वयं धन्या यैर्दृष्टो गणनायकः ब्रह्मभूतमयः साक्षात् प्रत्यक्षं पुरतः स्थितः एवं स्तुत्वा प्रहर्षेण ननृतुर्भक्तिसंयुताः शाश्रुनेत्रान् सरोमाञ्चान् दृष्ट्वा तान् ढुण्ढिरब्रवीत् एकदन्त उवाच वरं वृणुत देवेशा मनुयश्च यथेप्सितं दास्यामि तं न सन्देहो यद्यपि दुर्लभं भवेत् भवत्कृतं मदीयं तत् स्तोत्रं सर्वार्थदं भवेत् पठते शृण्वते देवा नानासिद्धिप्रदं द्विजाः
शत्रुनाशकरं चैव सुखानन्दप्रदायकम् पुत्रपौत्रादिकं सर्वं लभते पाठतो नरः। गृत्समद उवाच एवं तस्य वचः श्रुत्वा हर्षयुक्ताः सुरर्षयः ऊचुस्तमेकदन्तं ते प्रणम्य भक्तिभावतः। सुरर्षय ऊचुः यदि तुष्टोऽसि सर्वेश एकदन्तमहाप्रभो यदि देयो वरो नश्चेज्जहि दुष्टं मदासुरम् यदि देयो वरो नश्चेज्जहि दुष्टं मदासुरम्। सनकादिकमुनिकृतम् एकदन्तस्तोत्रं सम्पूर्णम्। श्रीगणपत्यथर्वशीर्षम्। ॐ भद्रं कर्णेभिरिति शान्तिः। हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वक्ष्मि सत्यं वक्ष्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुष्यरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः
नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतद् अथर्वशिरो योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोपपातकात् प्रमुच्यते सायमधियानो दिवसकृतं पापमनाशयति प्रातर्धियानो रात्रिकृतं पापमनाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापेयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनस्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद। ॐ भद्रं कर्णेभिरिति शान्तिः शान्तिः शान्तिः।